श्री अनंत कृष्ण वरद राजाष्टकम् श्री भूमि नीला परिसेव्यमान मनंत कृष्णम वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनंदयन् स्वान विराम मूर्त्या योगं हरग्राम जनान् पुनीते यनंत कृष्णं वरदे शमीडे भक्तान जनान पालन दक्षमेकं विभुं श्रियाश्लीष्यतनु महांतं सुपर्ण पक्षो परिरोचमान मनंत कृष्णं वरदे शमीडे सूर्यस्य कांत्या सदृशैर्विराजत् रत्नेह समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदे शमीडे अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्ते परिदृश्यमान मनंत कृष्णं वरदे शमीडे नमन्ति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदे शमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदान दक्ष मनंत कृष्णं वरदे शमीडे कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनंत कृष्णं वरदे शमीडे अनंत कृष्णांश कृपावलोका दघं हरग्राम जदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञां गृहिणातु देवो वरदेश विष्णु श्रीभूमि नीला परिसेव्यमान मनंत कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनंदयन् स्वान विराम मूर्त्या योगं हरग्राम जनान् पुनीते यनंत कृष्णं वरदे शमीडे भक्तान् जनान् पालन दक्षमेकं विभुं श्रियाश्लीष्यतनु महांतं सुपर्ण पक्षो परिरोचमान मनंत कृष्णं वरदे शमीडे सूर्यस्य कांत्या सदृशैर्विराजत् रत्नेह समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदे शमीडे अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्ते परिदृश्यमान मनंत कृष्णं वरदे शमीडे नमन्ति देवः
सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनन्त कृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्त कृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनन्त कृष्णं वरदेशमीडे अनन्त कृष्णस्य कृपावलोका दघं हरग्रा मजदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृह्णातु देवो वरदेश विष्णुः श्रीभूमि नीला परिसेव्यमाना मनन्त कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्यां योगं हरग्रामजनान् पुनीते यनन्त कृष्णं वरदेशमीडे भक्तान् जनान् पालनदक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमान मनन्त कृष्णं वरदेशमीडे सूर्यस्य कान्त्या सदृशैर्विराजत् रत्नैः समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनन्त कृष्णं वरदेशमीडे अनन्त संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनन्त भक्तेः परिदृश्यमान मनन्त कृष्णं वरदेशमीडे नमन्ति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनन्त कृष्णं वरदेशमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनन्त कृष्णं वरदेशमीडे कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनन्त कृष्णं वरदेशमीडे अनन्त कृष्णस्य कृपावलोका दघं हरग्रा मजदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृह्णातु देवो वरदेश विष्णुः श्रीभूमि नीला परिसेव्यमाना मनन्त कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्यां
योगं हरग्राम जनान पुनीते यनंत कृष्णं वरदे शमीडे भक्तान जनान पालन दक्षमेकं विभुं श्रियाश्लीष्यतनु महांतं सुपर्ण पक्षो परिरोचमान मनंत कृष्णं वरदे शमीडे सूर्यस्य कांत्या सदृशैर्विराजत् रत्नैः समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदे शमीडे अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्तेः परिदृश्यमान मनंत कृष्णं वरदे शमीडे नमन्ति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदे शमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनंत कृष्णं वरदे शमीडे कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनंत कृष्णं वरदे शमीडे अनंत कृष्णांश कृपावलोका दघं हरग्राम जदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृहिणातु देवो वरदेश विष्णु श्रीभूमि नीला परिसेव्यमान मनंत कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्यां योगं हरग्राम जनान् पुनीते यनंत कृष्णं वरदे शमीडे भक्तान् जनान् पालन दक्षमेकं विभुं श्रियाश्लीष्यतनु महांतं सुपर्ण पक्षो परिरोचमान मनंत कृष्णं वरदे शमीडे सूर्यस्य कांत्या सदृशैर्विराजत् रत्नैः समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदे शमीडे अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्तेः परिदृश्यमान मनंत कृष्णं वरदे शमीडे नमन्ति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदे शमीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं
మనంత కృష్ణం వరదేశమీడే కృష్ణం నమస్కృత్య మహామునీంద్రా స్వానందతుష్ట విగతాన్యవాచ తం స్వానుభూత్యే భవ పాద్మవంద్య మనంత కృష్ణం వరదేశమీడే అనంత కృష్ణాంశ కృపావలోకా దఘంహరగ్రా మజదీక్షితేన సుసూక్తిమాలా రచితాం మనోజ్ఞాం గృహిణాతు దేవో వరదేశ విష్ణుః శ్రీభూమి నీలా పరిసేవ్యమాన మనంత కృష్ణం వరదాఖ్య విష్ణు అఘోఘ విధ్వంసకరం జనానాం అఘం హరేశం ప్రభజే సదాహం తిష్ఠన్ స్వధిష్ణే పరితో విపశ్యన్ ఆనందయన్ స్వాన విరామమూర్త్యా యోగం హరగ్రామ జనాన్ పునీతే యనంత కృష్ణం వరదేశమీడే భక్తాన్ జనాన్ పాలన దక్షమేకం విభుం శ్రియాశ్లీష్యతను మహాంతం సుపర్ణ పక్షో పరిరోచమాన మనంత కృష్ణం వరదేశమీడే సూర్యస్య కాంత్యా సదృశైర్విరాజత్ రత్నః సమాలం కృతవేషభూషం తమో వినాశాయ ముహుర్ముహుత్వా మనంత కృష్ణం వరదేశమీడే అనంత సంసార సముద్రతార నౌకాయితం శ్రీపతిమాననాబ్జం అనంత భక్తేః పరిదృశ్యమాన మనంత కృష్ణం వరదేశమీడే నమంతి దేవః సతతం యమేవ కిరీటినం గదినం చక్రిణం తం వైఖానసః సూరిభిరర్చయంత మనంత కృష్ణం వరదేశమీడే తనోతి దేవః కృపయా వరాన్యో చిరాయుషం భూతిమనన్యసిద్ధిం తం దేవదేవం వరదానదక్ష మనంత కృష్ణం వరదేశమీడే కృష్ణం నమస్కృత్య మహామునీంద్రా స్వానందతుష్ట విగతాన్యవాచ తం స్వానుభూత్యే భవ పాద్మవంద్య మనంత కృష్ణం వరదేశమీడే అనంత కృష్ణాంశ కృపావలోకా దఘంహరగ్రా మజదీక్షితేన సుసూక్తిమాలా రచితాం మనోజ్ఞాం గృహిణాతు దేవో వరదేశ విష్ణుః శ్రీభూమి నీలా పరిసేవ్యమాన మనంత కృష్ణం వరదాఖ్య విష్ణు అఘోఘ విధ్వంసకరం జనానాం అఘం హరేశం ప్రభజే సదాహం తిష్ఠన్ స్వధిష్ణే పరితో విపశ్యన్ ఆనందయన్ స్వాన విరామమూర్త్యా యోగం హరగ్రామ జనాన్ పునీతే యనంత కృష్ణం వరదేశమీడే భక్తాన్ జనాన్ పాలన దక్షమేకం విభుం శ్రియాశ్లీష్యతను మహాంతం సుపర్ణ పక్షో పరిరోచమాన మనంత కృష్ణం వరదేశమీడే
सूर्यस्य कांत्या सदृशैर्विराजत् रत्नैः समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदे शमीडे। अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्तेः परिदृश्यमानं मनंत कृष्णं वरदे शमीडे। नमन्ति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदे शमीडे। तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदान दक्ष मनंत कृष्णं वरदे शमीडे। कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनंत कृष्णं वरदे शमीडे। अनंत कृष्णस्य कृपावलोका दघं हरग्रा मजदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृहिणातु देवो वरदेश विष्णुः। श्रीभूमि नीला परिसेव्यमाना मनंत कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्या योघं हरग्राम जनान् पुनीते यनंत कृष्णं वरदे शमीडे। भक्तान् जनान् पालन दक्षमेकं विभुं श्रियाश्लीष्यतनु महांतं सुपर्ण पक्षो परिरोचमान मनंत कृष्णं वरदे शमीडे। सूर्यस्य कांत्या सदृशैर्विराजत् रत्नैः समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदे शमीडे। अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्तेः परिदृश्यमानं मनंत कृष्णं वरदे शमीडे। नमन्ति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदे शमीडे। तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदान दक्ष मनंत कृष्णं वरदे शमीडे। कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनंत कृष्णं वरदे शमीडे। अनंत कृष्णस्य कृपावलोका दघं हरग्रा
मज दीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृहिणातु देवो वरदेश विष्णु। श्रीभूमि नीला परिसेव्यमान मनंत कृष्ण वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनंदयन् स्वान विराम मूर्त्यां योघं हरग्राम जनान् पुनीते यनंत कृष्णं वरदेशमीडे भक्तान् जनान् पालन दक्षमेकं विभुं श्रियाश्लीष्यतनु महांतं सुपर्ण पक्षो परिरोचमान मनंत कृष्णं वरदेशमीडे सूर्यस्य कांत्या सदृशैर्विराजत् रत्नेः समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदेशमीडे। अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्तेः परिदृश्यमान मनंत कृष्णं वरदेशमीडे। नमन्ति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदेशमीडे। तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्ष मनंत कृष्णं वरदेशमीडे। कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनंत कृष्णं वरदेशमीडे। अनंत कृष्णांश कृपावलोका दघं हरग्रा मजदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृहिणातु देवो वरदेश विष्णु। श्रीभूमि नीला परिसेव्यमान मनंत कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनंदयन् स्वान विराम मूर्त्यां योघं हरग्राम जनान् पुनीते यनंत कृष्णं वरदेशमीडे भक्तान् जनान् पालन दक्षमेकं विभुं श्रियाश्लीष्यतनु महांतं सुपर्ण पक्षो परिरोचमान मनंत कृष्णं वरदेशमीडे सूर्यस्य कांत्या सदृशैर्विराजत् रत्नेः समालं कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदेशमीडे। अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्त
करते हैं परिदृश्य मानव मनंत कृष्ण वरदेश मीडे नमति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदेश मीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनंत कृष्णं वरदेश मीडे कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनंत कृष्णं वरदेश मीडे अनंत कृष्णस्य कृपावलोका दघं हरग्रा मजदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृहणातु देवो वरदेश विष्णु श्रीभूमि नीला परिसेव्यमान मनंत कृष्णं वरदाख्य विष्णु अघोघ विध्वंसकरं जनानां अघं हरेशं प्रभजे सदाहं तिष्ठन् स्वधिष्णे परितो विपश्यन् आनन्दयन् स्वानविराममूर्त्यां योघं हरग्राम जनान् पुनीते यनंत कृष्णं वरदेश मीडे भक्तान् जनान् पालन दक्षमेकं विभुं श्रियाश्लीष्यतनुं महान्तं सुपर्णपक्षो परिरोचमान मनंत कृष्णं वरदेश मीडे सूर्यस्य कांत्या सदृशैर्विराजत् रत्नैः समालङ्कृतवेशभूषं तमो विनाशाय मुहुर्मुहुत्वा मनंत कृष्णं वरदेश मीडे अनंत संसार समुद्रतार नौकायितं श्रीपतिमाननाब्जं अनंत भक्तेः परिदृश्यमान मनंत कृष्णं वरदेश मीडे नमति देवः सततं यमेव किरीटिनं गदिनं चक्रिणं तं वैखानसेः सूरिभिरर्चयन्त मनंत कृष्णं वरदेश मीडे तनोति देवः कृपया वरान्यो चिरायुषं भूतिमनन्यसिद्धिं तं देवदेवं वरदानदक्षं मनंत कृष्णं वरदेश मीडे कृष्णं नमस्कृत्य महामुनीन्द्रा स्वानन्दतुष्टा विगतान्यवाचः तं स्वानुभूत्ये भवपाद्मवन्द्य मनंत कृष्णं वरदेश मीडे अनंत कृष्णस्य कृपावलोका दघं हरग्रा मजदीक्षितेन सुसूक्तिमाला रचिता मनोज्ञा गृहणातु देवो वरदेश विष्णुः।